ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावीव सिन्धुं दुरितात्यग्निः तां अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयानभ्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पुश्च पृथ्वी बहुलान उर्वी भवातो कायतनयाय संयोः विश्वानिनो दुर्गः जातवेदु सिन्धूर्ननावदुरितातिपर्षि अग्ने अत्रिवन्मनसा बुद्ध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात् सधस्थात् शनः पर्षदति दुर्गाणि विश्वक्षामध्ये भूवति दुरितात्यग्निः प्रत्नोऽसि गमिड्यो अध्वरेषु शनाच्च होतानभ्यश्च सत्सि श्वाञ्चा आग्ने तनुवं पिप्रयस्वस्मभ्यं च सौभगमा यजस्व गोभिर्जुष्टमयूजुनिषिक्तं तवे इन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिशम्बशानो वैष्णवीं लोक इह मादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः।